सुप्रभातम आजिर पंचांग ओ अमृत वचन। सुप्रभातम अद्य दिवसस्य पञ्चाङ्गम्। अद्य श्री श्वेतवराह कल्पस्य वैवस्वतमन्वन्तरः द्वितीयपरार्धः दक्षिणायनः हेमन्त ऋतुः मार्गशिरमासस्य कृष्णपक्षसप्तमी तिथिः भृगुवासरश्च चुकाप्त षड्विंशत्यधिक एकपञ्चाशत्शतं विक्रमसंवत् 81-द्विसहस्रं नवेम्बर् मासस्य 22 तारिका। अद्य दिवसः सर्वेषां कृते मङ्गलमयं भवतु इति विभुपदारविन्दयोः विनम्रप्रार्थना। सृष्टिकर्त्ताଙ୍କୁ ଯେତେବେଳେ ଜାଣିପାରିବ ସେତେବେଳେ ସୃଷ୍ଟିର ପ୍ରତ୍ୟେକ ବିଷୟର ମୂଲ୍ୟବୋଧ କରିହେବ।